पहचान, जो अपने बुलंद हौसलों से सामाजिक बेड़ियां तोड़कर लिख रही। छत्तीसगढ़ यात्रायाः द्वितीये दिने अद्य राष्ट्रपतिवर्या बिलासपुरस्थिते गुरुघासीदास विश्वविद्यालयस्य दीक्षान्तसमारोहे भविष्यति सम्मिलिता। मा महामाया मन्दिरे करिष्यति पूजाम्। इसरो संस्थानस्य अध्यक्षेण उक्तं सौरभाभियानम् आदित्य L1 इत्येतत् प्रक्षेपणार्थम् अस्ति सज्जम्। 15 लाख किलोमीटर मितं दौर्यं पूरयिष्यति आदित्य L1 इत्येतत्। अत्याधुनिकस्य नवनिर्मितस्य महेन्द्रगिरि नामधेयस्य युद्धपोतस्य अद्य मुम्बय्यां करिष्यते जलावतरणम्। उपराष्ट्रपतिः तत्र समारोहे भविष्यति मुख्यातिथिः। सिंगापुर देशे राष्ट्रपति निर्वाचनाय मतदानम् अद्य। त्रिकोणीय द्वन्द्वे पूर्वमन्त्री भारतीय मूलस्य च थर्मन् षण्मुगारत्नं शीर्षपदाय यतते। पाकिस्तानस्य खैबर पख्तूनख्वा प्रान्ते सेनायाम् आत्मघात्याक्रमणम्। 9 सैनिकाः मृताः। केनापि संघटनेन एतावता न स्वीकृतम् आक्रमणदायित्वम्। विश्व चैंपियनशिप इत्यत्र भारताय स्वर्ण पदक विजेता नीरज चोपड़ाः ज्यूरिख डायमंड लीग इत्यत्र द्वितीये स्थाने। अन्त्यचक्रे च कृतवान् प्रवेशम्। तत्रैव भारतस्य मुरली श्रीशंकरः अपि लॉन्ग जंप इत्यत्र डायमंड लीग इत्यस्य अन्त्यचक्रे। अधुनैव प्रवर्तमानेन चतुरंगमानांकानुसारेण भारतस्य डी गुकेशः 8मे स्थाने प्राप्तः। विश्वनाथानन्दं पृष्ठतः कृत्वा भारतस्य शीर्षक्रमिकः क्रीडकः अभवत् डी गुकेशः। अभिवादये, अहमस्मि गवीषद्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मु वर्यायाः छत्तीसगढ़ यात्रायाः अद्य द्वितीयं दिनमस्ति। राष्ट्रपतिः अद्य बिलासपुरस्य गुरुघासीदास विश्वविद्यालयस्य दीक्षान्तसमारोहे सम्मिलिता भविष्यति। सहैव राष्ट्रपतिः रायपुरस्य राजभवने छत्तीसगढ़ राज्यस्य विशेष वंचित जनजाति समूह सदस्यैः सह वार्तालापं करिष्यति। तत्रैव राष्ट्रपतिवर्या मां महामाया मन्दिरे पूजाम् अर्चनां च करिष्यति। इतः पूर्वं गतदिने राष्ट्रपतिः रायपुरे सकारात्मक परिवर्तनस्य वर्षः इति विषयाधारितस्य राज्यस्तरीयस्य कार्यक्रमस्य शुभारम्भम् अकरोत्। एषः कार्यक्रमः ब्रह्मकुमारी संस्थया आयोजितः अस्ति। राष्ट्रपतिवर्या उक्तवती यत् एषः कालः यतः प्रविधिपरः अस्ति, अतः अस्माभिः किञ्चित् कालं प्रविधिपरेभ्यः उपकरणेभ्यः दूरमपि स्थातव्यं, यतः अस्माकं शारीरिक मानसिक स्वास्थ्याय एतत् अत्यन्तम् आवश्यकमस्ति। भारतीयान्तरिक्षानुसन्धान संघटनस्य महत्वाकांक्षिणं भारतस्य च प्रथमं सौराभियानम् आदित्य L1 इत्येतत् प्रक्षेपणार्थं सज्जम् अस्ति। एतत् हि सितंबर मासस्य द्वितीये दिनाङ्के प्रातः 10:12 वादने प्रक्षेपयिष्यते। भारतीयान्तरिक्षानुसन्धान संघटनस्य प्रमुखः S सोमनाथः आदित्य L1 इत्याख्ये सौराभियाने उक्तवान् यत् वयम् उपग्रहस्य प्रक्षेपणार्थं सर्वथा सज्जिताः स्मः। उपग्रहः प्रक्षेपणतन्त्रं च सज्जितमस्ति। एतेन सम्बद्धस्य वाहनस्य प्रक्षेपणपूर्वाभ्यासः आन्तरिकपरीक्षणं च सम्पन्नताम् अगच्छताम्। चतुर्मासिकम् आदित्य L1 इति एतत् अभियानं 15 लाख किलोमीटर मितं दौर्यं सम्पूरयिष्यति। आदित्य L1 इति सूर्यस्य पृष्ठे कोरोनल तापनं, कोरोनल द्रव्यमानोत्सर्जनं, पूर्ववर्ती ज्वालनम् अथ साकल्येन ज्वालन प्रक्रियाः च अवगन्तुं प्रयतेत। सूर्ये घटमानानां प्रचण्ड सौरोत्पातानाम् अपि अध्ययनम् एतस्य उद्देश्यं भविष्यति।
आदित्य L1 इति सूर्यस्य अध्ययनं कर्तुं प्रथमा अन्तरिक्षाधारिता प्रयोगशाला अपि सम्भविष्यति। एतत् सकलमपि सौराभियानं सर्वथा स्वदेशसम्बद्धमस्ति इति ध्यातव्यम्। Just getting ready for the launch. The rocket and satellite is ready. We completed the rehearsal for the launch. We have to start the countdown. महेन्द्रगिरि इत्याख्यस्य अत्याधुनिकस्य नवनिर्मितस्य च युद्धपोतस्य अद्य मुम्बईनगरे जलावतरणं स्यात्। एतस्य युद्धपोतस्य निर्माणं नौसैनिकरिक्थेन समं स्वदेशरक्षाक्षमताप्रणाल्या विहितमस्ति। युद्धपोतस्य नामकरणम् ओडिशायाः पूर्ववर्तिघट्टे स्थितस्य महेन्द्रगिरिपर्वतशिखरस्य नाम्ना विहितमस्ति। प्रोजेक्ट 17A इत्येतस्याः श्रेण्याः युद्धपोतशृङ्खलायाः अन्तर्गतं विकसितः एषः युद्धपोतः अस्ति। प्रोजेक्ट 17A क्रमिकाणां युद्धपोतानां प्रारूपनिर्माणं नौसेनाद्वारा स्वयमेव कृतमस्ति। एतत् कार्यम् आत्मनिर्भर नौसेनायाः निर्माणे विश्वासपरां प्रगतिं प्रदर्शयति। NCERT इति राष्ट्रियशैक्षिकानुसन्धानप्रशिक्षणपरिषत् 63तमं स्थापनादिवसम् आमानयति। स्थापनायाः 6 दशकेषु NCERT द्वारा विद्यालयीयशिक्षाक्षेत्रे उत्कृष्टतायै महत्त्वपूर्णाः पदक्षेपाः कृताः, येषु विद्यालयीयपाठ्यक्रमाणां विकासः अपि सम्मिलितः अस्ति। अवधातव्यं यत् राष्ट्रियशैक्षिकानुसन्धानप्रशिक्षणपरिषत् अधुना नूतनराष्ट्रियशिक्षानीतेः अनुसारं विद्यालयच्छात्रेभ्यः पाठ्यपुस्तकानि सज्जीकरोति। सिंगापुरे अद्य नवमराष्ट्रपतेः निर्वाचनाय मतदानं स्यात्। त्रिकोणीये द्वन्द्वे पूर्वमन्त्री भारतीयमूलस्य थर्मन् षण्मुगारत्नम् इत्येषः अग्रत्वं भजमानः अस्ति। भारतीयमूलस्य सिंगापुरे लब्धजन्मा 60-वर्षीयः अर्थशास्त्री षण्मुगारत्नं देशस्य संस्कृतेः जगति विकसनपरं सङ्कल्पनं कृत्वा औपचारिकरूपेण राष्ट्रपतिपदाय स्वीयम् अभियानम् आरब्धवान्। एतदतिरिच्य चीनमूलस्य अपि एकः जनः सिंगापुरे राष्ट्रपतिपदनिर्वाचने प्रत्याशित्वेन अस्ति। पाकिस्तानस्य सैन्यसमूहम् आलक्ष्य आतङ्कवादिनः आत्मघात्याक्रमणं कृतवन्तः। अत्रान्तरे 9 सैनिकाः मृताः, 20 अन्ये च व्रणिताः जाताः। सुरक्षाधिकारिभिः विज्ञापितं यत् द्विचक्रिकायाने स्थितः आत्मघात्याक्रमणकारी खैबर पख्तूनख्वा प्रान्तस्य बन्नू जनपदे सेनासमूहम् आलक्ष्य आक्रमणं दुरापादितवान्। साम्प्रतं यावत् न केनापि सङ्घटनेन आक्रमणस्य उत्तरदायित्वं स्वीकृतम्। फिलिपीन् देशस्य राजधान्यां मनीला नगर्याम् एकस्मिन् भाण्डारे अग्निकाण्डं दुरापन्नं, येन 16 जनाः मृताः, 3 अन्ये च व्रणिताः जाताः। अधिकारिणाम् अनुसारं द्वितलीये भवने अग्निकाण्डम् एतत् दुरापन्नम्। दुर्घटनायाः कारणान्वीक्षणं प्रवर्तमानं तत्र अस्ति। गतदिने विश्वसंस्कृतदिवसः देशेन आचरितः। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी संस्कृतभाषानुरागिभ्यः ट्वीट् सन्देशेन शुभकामनाः दत्तवान्। प्रधानमन्त्री ट्वीट् सन्देशे लिखितवान्, विश्वसंस्कृतदिवसे मम शुभकामनाः। संस्कृताय ये उत्साहिनः सन्ति तेषाम् अहम् अभिनन्दनं करोमि। संस्कृतस्य भारतेन सह विशेषः सम्बन्धः अस्ति। अहम् आग्रहं करोमि यत् संस्कृतदिवसम् आमानयितुं सर्वे संस्कृतप्रेमिणः सेलिब्रेटिंग संस्कृत इत्येतत् हैशटैग इति उपयुज्य एकं संस्कृतवाक्यं ट्विटर पटले अवश्यं लिखन्तु इति। प्रधानमन्त्री अपि एतदवसरे संस्कृतभाषया सन्देशं लिखितवान्। तम् अनुसरन्तः सहस्रशः संस्कृतप्रेमिणः अपि ट्विटर सञ्चारमाध्यमे संस्कृतवाक्यानि लिखितवन्तः। गतमासस्य 25 दिनाङ्कतः 31 दिनाङ्कं यावत् श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये संस्कृत सप्ताह महोत्सवस्य सम्पूर्ति उत्सवः सोल्लासं समायोजितं गतः, यत्र कार्यक्रमस्य अध्यक्षः प्रोफेसर मुरली मनोहर पाठकवर्यः संस्कृतं जनभाषां कर्तुम् आह्वानं कृतवान्। कार्यक्रमे मुख्यातिथिरूपेण उपस्थितः राज्यसभा सांसदः प्रोफेसर राकेश सिन्हा संस्कृतं भारतस्य गौरवभाषारूपेण प्रकाशितवान्। अत्र कार्यक्रमे श्री लाल बहादुर राष्ट्रीय संस्कृत विश्वविद्यालयस्य यशस्विनः पीठप्रमुखः, विभागाध्यक्षाः, छात्राः, अन्ये कर्मिणः च उपस्थिताः आसन्। ज्यूरिख डायमंड लीग इत्येतस्याः प्रतियोगितायाः अन्तर्गतं क्रीडितायां पुरुषाणां जैवलिन थ्रो इवेंट इत्यत्र स्पर्धायां भारतीयः
नीरजचोपड़ाः द्वितीयं स्थानं प्राप्तवान्। सद्यः एव आयोजितायां विश्व एथलेटिक्स चैंपियनशिप इत्येतस्यां प्रतियोगितायां स्वर्णपदकविजेता नीरजचोपड़ाः 85.71 मीटर मितं यावत् कुन्तकक्षेपकं विधाय द्वितीयं स्थानम् अर्जितवान्। एतेन सममेव नीरजः सितंबर मासस्य 17 दिनाङ्के आयोक्ष्यमाणायाः डायमंड लीग स्पर्धायाः निर्णायकचक्रे स्थानं सुनिश्चितवान्। अवधेयं यत् प्रतियोगितायां याकूब वेडलेच इत्येषः प्रथमं स्थानम् अर्जितवान्। डी गुकेशः भारतस्य शीर्षक्रमिकः चतुरङ्गक्रीडकः सञ्जातः। सद्यः प्रकाशिते मानाङ्के चतुरङ्गक्रीडकः डी गुकेशः 8मे स्थाने अस्ति। सः विश्वनाथन् आनन्दं पराजितवान्। ध्येयं यत् 37 वर्षानन्तरं विश्वनाथन् आनन्दः केनापि पराजितः। सद्यः एव खेलितायां चतुरङ्गविश्वचषकस्पर्धायां डी गुकेशः अद्भुतं प्रदर्शनं कृत्वा प्रागुपान्त्यचक्रं प्राप्तवान् आसीत्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।